अध श्रीदत्तात्रेय अष्टोत्तरशतनामावलिः ॐ अनसूयासुताय नमः ॐ दत्ताय नमः ॐ अत्रिपुत्राय नमः ॐ महामुनये नमः ॐ योगीन्द्राय नमः ॐ पुण्यपुरुषाय नमः ॐ देवेशाय नमः ॐ जगदीश्वराय नमः ॐ परमात्मने नमः ॐ परस्मै ब्रह्मणे नमः ॐ सदानन्दाय नमः ॐ जगद्गुरवे नमः ॐ नित्यतृप्ताय नमः ॐ निर्विकाराय नमः ॐ निर्विकल्पाय नमः ॐ निरञ्जनाय नमः ॐ गुणात्मकाय नमः ॐ गुणातीताय नमः ॐ ब्रह्मविष्णुशिवात्मकाय नमः ॐ नानारूपधराय नमः ॐ नित्याय नमः ॐ शन्ताय नमः ॐ दान्ताय नमः ॐ कृपानिधये नमः ॐ भक्तिप्रियाय नमः ॐ भवहराय नमः ॐ भगवते नमः ॐ भवनाशनाय नमः ॐ आदिदेवाय नमः ॐ महादेवाय नमः ॐ सर्वेशाय नमः ॐ भुवनेश्वराय नमः ॐ वेदान्तवेद्याय नमः ॐ वरदाय नमः ॐ विश्वरूपाय नमः ॐ अव्ययाय नमः ॐ हरये नमः ॐ सच्चिदानन्दाय नमः ॐ सर्वेशाय नमः ॐ योगीशाय नमः ॐ भक्तवत्सलाय नमः ॐ दिगम्बराय नमः ॐ दिमूर्तये नमः ॐ दिव्यभूतिविभूषणाय नमः ॐ अनादिसिद्धाय नमः ॐ सुलभाय नमः ॐ भक्तवाञ्छितदायकाय नमः ॐ एकाय नमः ॐ अनेकाय नमः ॐ अद्वितीयाय नमः ॐ निगमागमपण्डिताय नमः ॐ भुक्तिमुक्तिप्रदात् े नमः ॐ कार्तवीर्यवरप्रदाय नमः ॐ शाश्वताङ्गाय नमः ॐ विशुद्धात्मने नमः ॐ विश्वात्मने नमः ॐ विश्वतोमुखाय नमः ॐ सर्वेश्वराय नमः ॐ सदातुष्टाय नमः ॐ सर्वमङ्गलदायकाय नमः ॐ निष्कलङ्काय नमः ॐ निराभासाय नमः ॐ निर्विकल्पाय नमः ॐ निराश्रयाय नमः ॐ पुरुषोत्तमाय नमः ॐ लोकनाथाय नमः ॐ पुराणपुरुषाय नमः ॐ अनघाय नमः ॐ अपारमहिम्ने नमः ॐ अनन्ताय नमः ॐ आद्यन्तरहिताकृतये नमः ॐ संसारवनदावाग्नये नमः भवसागरतारकाय नमः ॐ श्रीनिवासाय नमः ॐ विशालाक्षाय नमः ॐ क्षीराब्धिशयनाय नमः ॐ अच्युताय नमः ॐ सर्वपापक्षयकराय नमः ॐ तापत्रयनिवारणाय नमः ॐ लोकेशाय नमः ॐ सर्वभूतेशाय नमः ॐ व्यापकाय नमः ॐ करुणा मयाय नमः ॐ ब्रह्मादिवन्दितपदाय नमः ॐ मुनिवन्द्याय नमः ॐ स्तुतिप्रियाय नमः ॐ नामरूपक्रियातीताय नमः ॐ निःस्पृहाय नमः ॐ निर्मलात्मकाय नमः ॐ मायाधीशाय नमः ॐ महात्मने नमः ॐ महादेवाय नमः ॐ महेश्वराय नमः ॐ व्याघ्रचर्माम्बरधराय नमः ॐ नागकुण्डलभूषणाय नमः ॐ सर्वलक्षणसम्पूर्णाय नमः ॐ सर्वसिद्धिप्रदायकाय नमः ॐ सर्वज्ञाय नमः ॐ करुणासिन्धवे नमः ॐ सर्पहाराय नमः ॐ सदाशिवाय नमः ॐ सह्याद्रिवासाय नमः ॐ सर्वात्मने नमः ॐ भवबन्धविमोचनाय नमः ॐ विश्वम्भराय नमः ॐ विश्वनाथाय नमः ॐ जगन्नाय नमः ॐ जगत्प्रभवे नमः इति श्रीदत्तात्रेय अष्टोत्तरशतनामावली सम्पूर्णम्